प्रत्यागविनियोगध्यानं विभ्रगंसाग्रगणेषुतापपरिघान् षोडङ्घुसुण्डीशिरां शङ्खं सां दधति करे त्रिनयना सर्वाङ्गभूषाकृता नीलस्मं दिदिमास्य पाददशका देवी महाकालिका जामस्त्वां स्वपितृहरं कमलयो अमृतं मधुकैटभं बिभ्राणनिशितमसि तथा त्रिशूलं कराक्षिनरचिरकतथा कपालं चामुण्डारविनिहितचण्डमुण्डमाला बालार्कप्रतिमरुते विजेतनीया ऐं ह्रीं क्लीं चामुण्डाय।